श्रीवाराही देवता कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः। श्रीवाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधि विष्णुहरीन्द्रादि मातृभैरवसेवितां ज्वलन्मणि गणप्रोक्त मकुटामा विलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रती मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदम् वार्ताली मे शिरः पातु घोराही पालमुत्तमम् नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्दिनी पातु मुखं मे पातु जम्बिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तथा चण्डोच्चण्डचोरुयुग्मं जानुनी शत्रुमर्दिनी जङ्गाद्वयं भद्रकाली महाकाली च गुल्पयोः पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षणी तथा युक्तायुक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षणतत्परं समस्तदेवता सर्वं सव्यं विष्णोः पुरार्दने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथा विधं भूतगणा न स्पृशन्ति कदाचन आपदः शत्रुचोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षाति सर्वदा इति श्रीवाराही देवता कवचं सम्पूर्णम्। श्रीवाराही देवता कवचम्। अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः। श्रीवाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधि विष्णुहरीन्द्रादि मातृभैरवसेवितां ज्वलन्मणि गणप्रोक्त मकुटामा विलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रती मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्ध्यं रक्षार्थं
घोरशत्रुनिवृत्तिदं वार्ताली मे शिरः पातु घोराही पालमुत्तमम् नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्दिनी पातु मुखं मे पातु जम्बिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कंठमादरात् स्कन्दौ मे पंचमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तथा चण्डोच्चण्डचोरुयुग्मं जानुनी शत्रुमर्दिनी जङ्गाद्वयं भद्रकाली महाकाली च गुल्पयोः पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षणी तथा युक्तायुक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे समर्त्य संयुक्तं भक्तरक्षणतत्परम् समस्तदेवता सर्वं सव्यं विष्णोः पुरार्दने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथा विधं भूतगणा न स्पृशन्ति कदाचन आपदः शत्रुचोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षाति सर्वदा इति श्रीवाराही देवता कवचं सम्पूर्णम्। श्रीवाराही देवता कवचम् अस्य श्रीवाराही कवचस्य त्रिलोचन ऋषिः अनुष्टुप् छन्दः श्रीवाराही देवता ॐ बीजं ग्लौं शक्तिः स्वाहेति कीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधि विष्णुहरीन्द्रादि मातृभैरवसेवितां ज्वलन्मणि गणप्रोक्त मकुटामा विलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रती मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृत्तिदं वार्ताली मे शिरः पातु घोराही पालमुत्तमम् नेत्रे वराहवदना पातु कर्णौ तथाञ्जनी घ्राणं मे रुन्दिनी पातु मुखं मे पातु जम्बिनी पातु मे मोहिनी जिह्वां स्तम्भिनी कंठमादरात् स्कन्दौ मे पंचमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु जगनं स्तम्भिनी तथा चण्डोच्चण्डचोरुयुग्मं
జానునీ శత్రుమర్దిని జంగాద్వయం భద్రకాళీ మహాకాళీ చ గుల్పయోః పాదాద్యంగులి పర్యంతం పాతు చోన్మత్త భైరవీ సర్వాంగం మే సదా పాతు కాలశంకర్షణీ తథా యుక్తాయుక్తస్థితం నిత్యం సర్వపాపాత్ ప్రముచ్యతే సర్వే సమర్త్య సంయుక్తం భక్తరక్షణ తత్పరం సమస్తదేవతా సర్వం సవ్యం విష్ణోః పురార్దనే సర్వశత్రువినాశాయ శూలినా నిర్మితం పురా సర్వభక్తజనాశ్రిత్య సర్వవిద్వేషసంహతిః వారాహీ కవచం నిత్యం త్రిసంధ్యం యః పఠేన్నరః తథావిధం భూతగణా న స్పృశంతి కదాచన ఆపదః శత్రుచోరాదిగ్రహదోషాశ్చ సంభవాః మాతా పుత్రం యథా వత్సం ధేనుః పక్ష్మేవ లోచనం తథాంగమేవ వారాహి రక్షాతి సర్వదా ఇతి శ్రీ వారాహి దేవతా కవచం సంపూర్ణం.